नमामीश्वरम सच्चिदानंद। बता, नमामीश्वरम सच्चिदानंद रूपम लसत्कुंडलम गोकुले भ्राज मानम यशोदा भियोलूखलाब्दा वमानम परमृष्टमत्यन्ततो द्रुते गोप्या रुदन्तमुहुर्नेत्र युग्मं व्रजन्तं करम्भोज युग्मेन शातङ्क नेत्रम् मुहुश्वासकम्पात्रिरेखाङ्क कण्ठं स्थितग्रैव दामोदरं भक्ति बद्धम् इति दृक्स्वलीलाभिरानन्द कुण्डे स्वघोषं निमज्जन्तमाख्या पयन्तम् तदीयेषु भक्तैर् जितत्वम्। जितत्वम होता है, जित्यम नहीं होता है। पुनः प्रेम तस्तंभ शतावृत्ति।